श्रीविष्णुस्तोत्रम् अदितिरुवाच। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन, सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने, सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे, सभक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः, तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः, तं नमामि जगद्येतुं समायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं, जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्जलक सेवारक्षितमस्तकः, अवापहु परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः, अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्तक्य संगानां शान्तानां करुणार्णवः, करोतु हात्मनः संगं तं देवं संगवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं, नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु, प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दनः, इति लोकस्य नेता यतस्तं नमामि जगद्गुरुम्। ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः, न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते, प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी, उर्वो वैश्य समुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत। मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः, मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत। ऋगजुः सामरूपाय सत्यस्वर्गतात्मने, शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन, सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने, सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे, सभक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः, तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः, तं नमामि जगद्येतुं समायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं, जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्जलक सेवारक्षितमस्तकः, अवापहु परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः, अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्तक्य संगानां शान्तानां करुणार्णवः, करोतु हात्मनः संगं तं देवं संगवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं, नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु, प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दनः, इति लोकस्य नेता यतस्तं नमामि जगद्गुरुम्। ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः, न जानन्ति परं भावं
तं वन्दे सर्वनायकम् हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक् सेवारक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक् सेवारक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं
यज्ञेश्वरं यज्ञकर्म यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्थं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक सेवारक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्थं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं
मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक् सेवारक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्थं वन्दे ज्ञानसाक्षिणम् यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक् सेवारक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्थं वन्दे ज्ञानसाक्षिणम् यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने
सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक सेवा रक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक सेवा रक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु हात्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी उर्वो वैश्यसमुत्पन्नः
पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक सेवा रक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु आत्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी उर्वो वैश्य समुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सभक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरः तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्जलक सेवा रक्षितमस्तकः अवापहु परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्तक्य संगानां शान्तानां करुणार्णवः करोतु आत्मनः संगं तं देवं संगवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धामं तं वन्दे लोकसाक्षिणं
हरिरूपी महादेव शिवरूपी जनार्दनः इति लोकस्य नेता यतस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्माया पाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मस्थोऽपि योगयानां दूरस्थ इव भासते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यसमुत्पन्नः पभक्त्यां शूद्रोऽभ्यजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषुः मुखात् कृष्टयथेन्द्रस्य प्राणादायुर्जायत ऋगजुः सामरूपाय सत्यस्वर्गतात्मने शशङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। इति श्री विष्णुस्तोत्रम् श्रीनारायणार्पणमस्तु। ओम श्रीनारायणाय नमः।